नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं पञ्चत्रिंशः सर्गः। मारीचाश्रमपुनर्गमनम्। ततः शूर्पणखा वाक्यं तच्छ्रुत्वा रोमहर्षणं सशिवानव्यनुज्ञाय कार्यं बुद्ध्वा जगामसः। तत्कार्यम् अनुगम्यान्तः यतावदुपलभ्य च दोषाणां च गुणानां च सम्प्रदार्य बलाबलम् इति कर्तव्यमित्येव कृत्वा निश्चयमात्मनः स्थिरबुद्धिस्ततो रम्यां यानशालामुपागमन्। यानशालां ततो गत्वा प्रच्छन्नो राक्षसाधिपः सूतं सञ्चोदयामास रथः संयोज्यतामिति। एवमुक्तक्षणेनैव सारथिर्लघुविक्रमः रथं संयोजयामास। तस्याभिमतमुत्तमं काञ्चनं रथमास्ताय कामगं रत्नभूषितं पिशाचवदनैर्युक्तं करैः कनकभूषणैः मेघप्रतिमनादेन सतेन धनदानुजः राक्षसाधिपति श्रीमान् ययौ नदनदीपतिं। सश्वेतवालव्यजनः श्वेतच्छत्रो दशाननः स्निग्धवैडूर्यसङ्काशः तप्तकाञ्चनकुण्डलः दशाश्चोविंशतिभुजो दर्शनीयपरिच्छदः त्रिदशारिर्मुनीन्द्रघ्नः दशशीर्ष इवाद्रिराड्। कामगं रथमास्ताय शुशुभे राक्षसेश्वरः विद्युन्मण्डलवान् मेघः सबलाग इवाम्बरे। सशैलं सागरानूपं वीर्यवानवलोकयन् नानापुष्पफलैर्वृक्षैः अनुकीर्णं सहस्रशः शीतमङ्गलतो याभिः पद्मिनीभिः समन्ततः विशालैराश्रमपतैः वेदिमद्भिरलङ्कृतं कदल्यटविसम्बादं नालिकेरोपशोभितं सालैस्तालैस्तमालैश्च पुष्पितैस्तरुभिर्वृतम्। अत्यन्तनियताहारैः शोभितं परमर्षिभिः नागैः सुपर्णैर्गन्धर्वैः किन्नरैश्च सहस्रशः आजैर्वैकानसैर्धूम्रैः बालकिल्यैर्मरीचिपैः जितकामैश्च सिद्धैश्च चारणैरुपशोभितं दिव्याभरणमाल्याभिः दिव्यरूपाभिरावृतं क्रीडादिविधिज्ञाभिः अप्सरोभिः सहस्रशः सेवितं देवपत्नीभिः श्रीमतीभिरुपासितं देवदानवसङ्कैश्च चरितं त्वं मृदाशिभिः। हंसक्रौञ्चप्लवाकीर्णं सारसैः सम्प्रणादितं वैडूर्यप्रस्तरं रम्यं स्निग्धं सागरतेजसां पाण्डराणि विशालानि दिव्यमाल्ययुतानि च तूर्यगीताभिजुष्टानि विमानानि समन्ततः तपसाजितलोकानां कामगान्यभिसम्पदन् गन्धर्वाप्सरसश्चैव ददर्श धनदानुजः निर्यासरसमूलानां चन्दनानां सहस्रशः वनानि पश्यन् सौम्यानि घ्राणतृप्तिकराणि च अगरूणां च मुख्यानां वनान्युपवनानि च तक्कोलानां च जाद्यानां फलानां च सुगन्धिनां
पुष्पाणि च तमालस्य गुल्पानि मरिचस्य च मुक्तानां च समूहानि शूष्यमानानि तीरतः शङ्कानां प्रस्तरं चैव प्रवालनिचयं तथा काञ्चनानि च शैलानि राजतानि च सर्वशः प्रस्रवाणि मनोज्ञानि प्रसन्नानि हृदानि च धनधान्योपपन्नानि स्त्रीरत्नैरावृतानि च हस्त्यश्वरदगाढानि नगराण्यवलोकयन् तं समं सर्वदा स्निग्धं मृदु संस्पर्शमारुतम् अनूपं सिन्धुराजस्य ददर्श त्रिदिवोपमम् तत्रापश्यत् समेकाभं न्यक्रोधमृषिभिर्वृतं समन्ताद्यस्य ता शाखाः शतयोजनमायताः यस्य हस्तिनमादाय महाकायं च कच्छपं भक्षार्थं गरुडशाखाम् आजगाम महाबलः तस्य तां सहसा शाखां भारेण पदगोत्तमः सुपर्णपर्णबहुलां बभञ्ज च महाबलः तत्र वैकानसामाशाः बालकिल्यामरीचिपाः आजाबभूवुर्धूम्रा च सङ्गदा परमर्षयः तेषां दयार्थं गरुडः तां शाखां शतयोजनां भग्नमादाय वेगेन तौ चोभौ गजकच्छपौ एकपादेन धर्मात्मा भक्षयित्वा तदामिषं निषादविषयं हत्वा शाकया पदगोत्तमः प्रकर्षमतुलं लेभे मोक्षयित्वा महामुनिन् सतेनैव प्रकर्षेण द्विगुणीकृतविक्रमः अमृतानयनार्थं वै चकारमतिमान्मतिम् अयोजालानि निर्मत्य भित्त्वा रत्नमयं गृहं महेन्द्रभवनात् गुब्धम् आजहारामृतं ततः तं महर्षिगणैर्जुष्टं सुपर्णकृतलक्षणं नाम्ना सुभद्रं न्यक्रोधं ददर्श धनदानुजः तं तु गद्वा परम्पारं समुद्रस्य नदीपतेः तदर्शाश्रममेकान्ते रम्ये पुण्ये वनान्तरे तत्र कृष्णाजिनधरं जडावल्कलधारिणं ददर्श नियताहारं मारीचं नाम राक्षसं रावणस्तं समागम्य विधिवत्तेन रक्षसा मारीचेनार्चितो राजा सर्वकामैरमानुषैः तं स्वयं पूजयित्वा तु भोजनेनोदकेन च अर्थोपहितया वाचा मारीचो वाक्यमब्रवीन् कच्चित् सुकुशलं राजन् लङ्कायां राक्षसेश्वर केनार्तेन पुनस्त्वं वै तूर्णमेवमिहागतः एवमुक्तो महातेजाः मारीचेन स रावणः तं तु पश्चादिदं वाक्यम् अब्रवीत् वाक्यकोविदः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे मारीचाश्रमपुनर्गमनं नाम 35 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।